श्री गणेशाय नमः। श्री गणपत्यर्थवशीर्षोपनिषत्। ओं भद्रम कर्णेभिः शृणुयाम देवाः, भद्रम पशेमाक्षभिर्यजत्राः, स्थिरैरङ्गैश्चुष्टुवाङ्गस्तनूर्भिर्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्रशवाः, स्वस्ति नः पूषा विश्वदेवेदाः, स्वस्ति नस्तारक्ष अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ओं शान्तिः शान्तिः शान्तिः। ओं नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। वृत्तं वच्मि, सत्यं वच्मि, अवत्वं माम् अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानुचानम्, अवशिष्यम्, अवपश्चातात्, अवपुरस्तात्, अवोत्तरातात्, अवदक्षिणातात्, अवचोर्ध्वातात्, अवाधरातात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं त्वत्तो जायते, सर्वजगदिदं त्वत्तस्तिष्ठति, सर्वजगदिदं त्वयि लयमेष्यति, सर्वजगदिदं त्वयं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्म, त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम। गणादि पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम्। एतत्तत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यम रूपम्, अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं, नादः सन्धानं संग्रहिता सन्धिः। शेषा गणेश विद्या, गणकः ऋषि, निःश्रुत गायत्री छन्दः, गणपतिर्देवता। ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं, रदं च वरदं हस्तेर्विभ्राणं मुषकध्वजं, रक्तं लम्बोदरं सूपकर्णकं, रक्तवाससं रक्तगन्धानुलिप्ताङ्गं, रक्तपुष्पैः पूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्, आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात्परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये नमः, प्रथमपतये नमस्तेऽस्तु लम्बोदराय, एकदन्ताय, विघ्ननाशिने शिवसुताय, वरदमूर्तये नमः। एतदथर्वशीर्षयोधिते स ब्रह्म भूयाय कल्पते, स सर्वविघ्नैर्न बाध्यते, स सर्वत्र सुखमेध्यते, स पञ्चमहापापात् प्रमुच्यते। सायम् अधियानो दिवस्कृतं पापं नाशयति, प्रातरधियानो रात्रिकृतं पापं नाशयति, सायं प्रातः प्रयुञ्जानो पापो अपापो भवति, सर्वत्राधियानो पविघ्नो भवति, धर्मार्थकां मोक्षं च विन्दति। इदमथर्वशीर्षं शिष्यायं न देयं, यो यदि मोहादास्यति स पापीयान् भवति। सहस्रावर्तनाध्यम्यं काममधिते तं तमनेन साधयेत्, अनेन गणपतिमभिषिञ्चति स वाग्मी भवति, चतुर्थया मनस्रं जपति स विद्यावान् भवति। इति अथर्ववर्णवाक्यं ब्रह्माद्यावरणं विद्यानं बिभेति कदाचनेति, यो दुर्वा अङ्कुरेर्यजति स वैष्णववणोपमो भवति, यो लार्जेर्यजति स यशोवान् भवति, स मेघावान् भवति, यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति, यः साज्यसमिद्भिर्यजति स सर्वलभते स सर्वलभते। अष्टब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति, सूर्यग्रहे महानद्यां प्रतिमां सन्निधौ वाग् जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महाप्रत्यवायात् प्रमुच्यते, स सर्वविद् भवति, स सर्वविद् भवति, य एवं वेद इत्युपनिषद।
ओम शांति ही शांति ही शांति ही। ओम भद्रम कर्णे भी श्रृणुयाम देवा भद्रम पशेमाक्ष भीर्यजत्रा सिरे रंगे सुष्टुवांगस्तनु व्यशेम देवहितं यदायु। स्वस्ति न इंद्रो वृद्रसवा स्वस्ति न पूषा विश्ववेदा स्वस्ति नस्तारक्ष अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति ही शांति ही शांति ही। श्री गणेशाय नमः।